नियतिकृत नियम रहितां ह्लादैकमयीमनन्य परतन्त्रां नवरस रुचिरां निर्मितिम् आदधति भारती कवेर्जयति। काव्य प्रकाशस्य दशमे उल्लासे अर्थालंकाराः विवेचिताः सन्ति। तत्र अपहनुतिः अलंकारः विचारितः। अग्रे क्रमः वर्तते श्लेषस्य समासोक्तेश्च। अद्य द्वौ अलंकारौ विचारणीयौ स्तः। तत्र प्रथमः श्लेषः। अत्र श्लेषः अर्थालंकारः। शब्दालंकारः यः श्लेषः तस्य निरूपणं नवमे उल्लासे विहितम्। अत्र अर्थयोः श्लेषः भवति। एकस्मिन्नेव शब्दे द्वयोः अर्थयोः श्लेषः एकवृन्तगत फलद्वय न्यायेन भवति। तत्रायं श्लेषः यथा एकस्मिन् वृन्ते द्वे फले संलग्ने भवतः तथैव अत्र एकस्मिन् शब्दे। इह प्रयुज्यमानाः शब्दाः परिवृत्ति सहिष्णवः भवन्ति। परिवृत्ति सहिष्णुत्वेन अयं श्लेषः अर्थगतः स्वीक्रियते। अस्य लक्षणम् उक्तं श्लेषः स वाक्य एकस्मिन् यत्रानेकार्थता भवेत् सः श्लेषः इति लक्ष्य निर्देशः अस्ति। लक्षण निर्देशः वर्तते यत्र एकस्मिन् वाक्ये अनेकार्थता भवेत् स श्लेषः। एवं एक वाक्य गता अनेकार्थता श्लेषः वर्तते इति लक्षणं पर्यवसन्नं भवति। एक वाक्य गता अनेकार्थता। अनेकः अर्थः यस्य तत् अनेकार्थम्। अनेकार्थस्य भावः अनेकार्थता। एक वाक्य
निष्ठा, अनेकार्थता, अनेकार्थ प्रतिपादकता, बोधकता या वर्तते सा एव श्लेषः। अनेकार्थता अस्य विग्रहः उक्तः अनेकः अर्थः यस्य तद्वाक्यम् अनेकार्थम्। तो यस्य इति षष्ठ्यर्थे बहुव्रीहिः स्वीकृतः। षष्ठ्यर्थः संबंधः भवति। अनेकेन अर्थेन एकस्य वाक्यस्य संबंधः षष्ठ्या यत्र बोध्यते असौ संबंधः प्रतिपादकत्वरूपः, बोधकत्वरूपः, प्रतिपाद्य प्रतिपादक भावरूपः वा अस्ति। तर्हि लक्षणं निष्कृष्टं भवति एक वाक्य निष्ठम अनेकार्थ प्रतिपादकत्वं श्लेषः वर्तते। अत्र वृत्तौ लिख्यते वाक्ये पदानि भवन्ति, शब्दाः भवन्ति, ते एकवाक्यगताः शब्दाः कीदृशाः भवेयुः? किं पदरूपाः शब्दाः एकार्थकाः भवेयुः अथवा अनेकार्थकाः भवेयुः? तर्हि काव्यप्रकाशकृता उच्यते वाक्यघटकानि पदानि एकार्थ प्रतिपादिकानि भवेयुः। एवं पदानां अभिधया एकार्थकता भवति, किंतु पदसमूह रूपस्य वाक्यस्य अनेकार्थकता भवति। एवं यह प्रयुज्यमानानि पदानि वस्तुतः एकार्थकानि भवन्ति, किंतु अपरः अर्थः यः प्रतीयते सो परः अर्थः पदानां लक्ष्यः भवति। लक्षणावशात् अत्र वाक्यस्य अनेकार्थकत्वं भवति इति टीकाकाराः वदन्ति। तदैव वृत्तेः संगतिः भवति। एकार्थ प्रतिपादकानाम एव, अर्थात शक्त्या अभिधया एकस्यैव अर्थस्य बोधकानां शब्दानां यत्र वाक्यदशायां
अनेकः अर्थः प्रतीयते तत्र वाक्ये श्लेषः स्वीक्रियते। तो अनेकः अर्थः यः वर्तते अर्थात अनेकार्थ प्रतिपादकत्वं यदस्ति स श्लेषः अस्ति। अत्र अर्थश्लेषे प्रयुज्यमानानि पदानि गवादि शब्दवत् हर्यादि शब्दवत् वा नानार्थकानि यभिधयैव अनेकार्थबोधकानि न भवन्ति अपितु अभिधया अत्र एकार्थकाः शब्दाः वाक्यत्वं प्राप्य अनेकार्थबोधकाः भवन्ति। तत्र एकः अर्थः तु शक्यः अभिधा बोध्यः अभिधा व्यापार विषयः भवति अपरश्च लक्षणा व्यापार विषयः इति विचारितं वर्तते। तर्हि एकार्थ प्रतिपादकानामेव शब्दानां पदरूपाणां शब्दानां एकस्मिन् वाक्ये यत्र अनेकार्थता स श्लेषः इति वक्तुं शक्यते। तत्र उदाहरणं दीयते उदयमयते दिङ्मालिन्यं निराकुरुते तरां नयति निधनं निद्रामुद्रां प्रवर्तयति क्रिया रचयति तरां स्वैराचार प्रवर्तन कर्तनं बत बत लसत्तेजः पुंजो विभाति विभाकरः। अत्र सुधासागरकारः यः काव्य प्रकाशस्य सुधासागर टीकायाः रचयिता भीमसेनः स प्रसंगं निर्दिशति यदत्र कश्चित् पुरोहितः कस्यचन राज्ञः अभिषेक काले वदति। राज्ञः अभिषेक समये सूर्यः अपि वर्तते आकाशे राजा अपि भूतले अभिषिच्यमानः वर्तते। एवं प्रसंगः निर्देशि भीमसेनेन। अत्र द्वौ अर्थौ विवक्षितौ। तत्र वदति विभाति कः तर्हि विभाकरः। विभाकरः सूर्यः
विशेष रूपेण भाति दीपते शोभते एवं विभाकर नामकः कश्चन अभिषिच्यमानः राजा शोभते। तर्हि सूर्यपक्षे अर्थः उदयमयते, विभाकरः सूर्यः उदयम् अयते प्राप्नोति। अयगतौ आत्मनेपदी धातुः। उदयम् अर्थात पूर्वाचलम, अयते प्राप्नोति। पुनः विभाकरः यह वर्तते राजा, सोऽपि उदयम् अयते संपद वृद्धिम, संपद यशः प्रभृतीनाम् उदयम् वृद्धिम अयते प्राप्नोति इति विभाकर पक्षे उदयम् अयते इति अर्थः। पुनः दिङ्मालिन्यं निराकुरुते तराम, अतिशयेन निराकुरुते, ततः तरप प्रत्ययः आमुच अतिशयेन निराकुरुते विनाशयति अपसारयति। किम तो दिङ्मालिन्यम, दिशां यत् मालिन्यं वर्तते, रात्रौ अंधकारवशात् यत् मालिन्यं मलिनस्वरूपं कार्ष्ण्यं तत् निराकुरुते स्वप्रभया दवयति, दूरं करोति इति सूर्यपक्षे अर्थः। पुनः राजपक्षे अयम राजा कीदृशः मालिन्यम प्रजासु दारिद्र्यवशात् यत मुखमालिन्यम वर्तते, दारिद्र्यवशात् कुवेशत्वं यत वर्तते, तत्कुवेशत्वं कार्ष्ण्यं मुखनिष्ठ विषाद सूचकं कार्ष्ण्यं निराकुरुते तराम, अतिशयेन विनाशयति। पुनः विभाकरः सूर्यः नयति प्रापयति। किम प्रापयति तन्निद्रामुद्राम, निद्रायाः या निद्रया या मुद्रा भवति, मनसः चेतसः सम्मीलनं भवति। मनः
पुरीतन्नामिकायां नाड्यां यदा प्रविशति तदा मुद्रितं संकुचितं मनः भवति। पुरीतन्नाड्यां प्रवेशः एव निद्रा वर्तते। तो निद्रायाः मुद्राया भवति, निद्रया मुद्रा वर्तते मनसः सम्मीलनं यदस्ति तत् प्रापयति। किं प्रापयति? णीय प्रापणे धातुः द्विकर्मकः वर्तते। अतः अत्र गौणं कर्म नलिनीं निधनं नयति, विनाशं नयति। सूर्ये उदिते सति निद्रयाजः चेतसः सम्मीलनं तत् निधनं प्राप्नोति, विनाशं प्राप्नोति। तो निद्रा मुद्रां दवयति सूर्यः। राजा किं करोति? निद्रा मुद्रा, ये अज्ञाने शयानाः भवन्ति जनाः, प्रजाः याः निरुत्साहाः भवन्ति, अज्ञान निद्रायां शयानाः सन्ति, संकुचिताः सन्ति। तो अज्ञान रूप निद्रा मुद्रां अज्ञानजन्यं निरुत्साहम् असौ निधनं प्रापयति, सोत्साहं करोति। एवं विभाकरः सूर्यः क्रियाः प्रवर्तयति। सूर्ये उदिते सति दैनिक्यः याः क्रियाः भवन्ति ताः क्रियाः संध्यावन्दनादिरूपाः अन्याश्च धर्मकामादि संबद्धाः क्रियाः सूर्यः प्रवर्तयति। निद्रा मुद्रां विद्राव्य सूर्ये समागते सर्वे सक्रियाः भवन्ति, स्वस्वकर्मसु प्रवृत्ताः भवन्ति। एवं राजा अपि क्रियाः प्रवर्तयति। ताः क्रियाः याः सन्ति धर्मशास्त्र सम्मताः, वेदादि सम्मताः याः क्रियाः सन्ति ताः प्रवर्तयति इत्यर्थः। अपरः अपि अर्थः कृतः अस्ति। सूर्यः निद्रामुद्रां निधनं नयति, एवं क्रियाः प्रवर्तयति। पुनः सूर्यः रचयतीतराम्, अतिशयेन रचयति, सृजति, करोति, स्वैराचार प्रवर्तन कर्तनम्। स्वैराचारः यः वर्तते, स्वच्छन्दाचारः
रात्रौ पुंश्चली प्रभृतीनां यभिसरणादिः उपपतिं प्रति अभिसारादिः स्वैराचारः स्वमनसे यत् रोचते तदनु गुणः आचारः। तो पुंश्चल्यादीनां यः स्वैराचारः स्वच्छन्दाचारः वर्तते तेषां स्वैराचाराणां प्रवर्तनस्य प्रवृत्तेः कर्तनं करोति। कृति छेदने छेदनं करोति रचयतीतराम् अर्थात अतिशयेन स्वैराचार प्रवृत्तिं विनाशयति। चौरादीनामपि रात्रौ यः स्वच्छन्दाचारः तान् दवयति स्वच्छन्दाचार प्रवृत्तेः कर्तनं करोति। राजा अपि यः स्वच्छन्दाचारः प्रजासु यः वेदशास्त्रं लोकाचारं वा उत्सृज्य यः स्वच्छन्दाचरणं वर्तते शास्त्रादि विहित नियमान् उल्लंघ्य यः व्यवहारः वर्तते तस्य तत्र या यत् प्रवर्तनं भवति प्रवृत्तिः तस्य कर्तनं करोति। एवं विभाकरः लसत्तेजः पुंजः लसतां प्रकाशमानानां तेजसां पुंजः वर्तते समूहः भवति। तेजः पुंजस्वरूपः विभाकरः सूर्यः। एवं लसतां तेजसां पराक्रमादीनां पुंजः वर्तते। अयं राजा। तेजः शब्दस्य पारिभाषिकः अर्थः वर्तते प्राणात्ययेपि स्वावमानस्य असहनम्। प्राणाः वरं गच्छन्तु किन्तु स्वावमानः रक्षणीयः। तो स्वाभिमानः रक्षणीयः। तो स्वापमानस्य असहनं तेजः। तो अयं तेजसः पुंजः राजा वर्तते। एवं इह द्वौ अर्थौ। तत्र उदय शब्दः वस्तुतः पूर्वाचले सूर्यस्य चंद्रस्य च प्राप्तिमेव अभिधावृत्त्या बोधयति। लक्षणया तु समृद्धेः अतिशयः औत्कट्यम् इत्यादि प्रतिपादयति।
मालिन्यम यपि अंधकार प्रयुक्तम यत् मालिन्य शब्दस्य एकः एव अर्थः मलिनता, किंतु वाक्ये तथा प्रयुक्तः मालिन्य शब्दः यत्र मालिन्यस्य हेतुः अंधकारः अपि भवति एवं च दारिद्र्यादि अपि मालिन्यस्य हेतुः। निद्रा शब्दः अपि चेतसः सम्मीलनं निद्रात् मनसः सम्मीलन रूपम एव अर्थम अभिधावृत्त्या बोधयति। लक्षणया तु अज्ञान जन्यम अविकाशम प्रतिपादयति। एवं अत्र उदयादयः ये शब्दाः सन्ति ते स्वभावतः एकार्थस्यैव प्रतिपादकाः सन्ति, किन्तु अस्मिन् वाक्ये विभाकर शब्दः यः प्रयुक्तः तद्वशात् लक्षणया समृद्ध्यादेः अपि अतिशयं बोधयन्ति। दारिद्र्य प्रभवम् अपि मालिन्यम् एते शब्दाः बोधयन्ति। तत्पदानि स्वभावतः एकार्थ प्रतिपादकानि सन्ति। तेजः शब्दस्यापि प्राणात्ययेपि स्वावमानस्य असहन रूपः अर्थः पारिभाषिकः एव। एवं विभाकर शब्दः यद्यपि तन्नाम्नि राजनी संकेतितः अतः असौऽपि पारिभाषिकः एव। विभाकर शब्दस्य मुख्यया वृत्त्या सूर्यवाचकत्वम् एव वर्तते। पारिभाषिकाः शब्दाः संकेतिताः शब्दाः लाक्षणिकाः एव इत्यपि एकः सिद्धान्तः वर्तते। एवं पदानि यत्र पृथक् पदानि यत्र अभिधया एकार्थबोधकानि किन्तु तेषां वाक्यभावे सति वाक्यत्वे सति यत्र अनेकार्थकता भवति तत्र अर्थश्लेषः स्वीकृतः भवति। अथवा विभाकर शब्दस्यापि राजनी संकेतितत्वेन विभाकर शब्दः भवतु नाम शक्त्या एव सूर्यस्य राजविशेषस्य च प्रकृतस्य उपस्थापकः, किन्तु अन्यानि यावन्ति पदानि सन्ति उदय मालिन्य निद्रा प्रभृतीनि यानि पदानि सन्ति
ते वस्तुतः रूढ़िशक्त्या एकस्यैव अर्थस्य बोधकानि सन्ति। एवं यत्र एकस्मिन् वाक्ये एकार्थ प्रतिपादकानां शब्दानां अनेकार्थकता, सा अनेकार्थकता श्लेषः वर्तते इति अभिप्रायः टीकासु प्रदर्शितः वर्तते। तस्य निष्कर्षः अत्र उक्तः। एवं अर्थश्लेषः अत्र उदयादि शब्दानां मालिन्यादि शब्दानां स्थाने तत्पर्यायवाचिनः अपि यदि प्रयोगः क्रियते तदापि द्विविधः अर्थः अत्र भवति। मालिन्य शब्दस्य स्थाने मलीमसत्व शब्दः यदि प्रयुज्यते, उदय शब्दस्य स्थाने तद्वाचकः अन्यः अपि एकार्थकः शब्दः उद्भवरूपः प्रयुज्यते, तदापि श्लेषः तिष्ठति। श्लेषत्वस्य विखंडना न भवति। तो उदयादि शब्दानां परिवृत्ति सहिष्णुत्वेन अर्थगतत्वम् अस्य श्लेषस्य स्वीक्रियते। एवं श्लेषः विचारितः। एतदग्रे अपरः अलङ्कारः वर्तते समासोक्तिः। समासेन संक्षेपेन यत्र द्वयोः अर्थयोः उक्तिः भवति सोऽलङ्कारः समासोक्तिः। यद्यपि श्लेषेऽपि द्वयोः अर्थयोः उक्तिः भवति, किन्तु श्लेषे विशेष्यवाचकं यत्पदं तदपि अनेकार्थं भवति। किन्तु समासोक्तौ विशेष्यवाचकं पदं एकार्थकं भवति। विशेषण वाचकानि विशेषणभूतानि पदानि नानार्थकानि भवन्ति। अतः लक्षणम् उच्यते परोक्तिः भेदकैः श्लिष्टैः समासोक्तिः। अत्र परस्य उक्तिः। पर शब्देन अत्र अप्रस्तुतः अर्थः विवक्षितः। प्रस्तुतस्य वर्णनं क्रियते। प्रस्तुतस्य वर्णनेन अप्रस्तुतस्यापि अर्थस्य प्रतीतिः भवति।
कस्मात् भवति श्लिष्टानि अत्र विशेषणानि भवन्ति। तो श्लिष्टैः भेदकैः, भेदक शब्दस्य अर्थः विशेषणं वर्तते। विशेषणं हि विशेष्यं सजातीयात् विशेष्यांतरात् भिन्नति। सजातीयात् सजातीयं यह पदार्थ भिन्नति सविशेषणम्। यथा श्वेतः अश्वः इति श्वेत गुणः कृष्णादि गुण विशिष्टेभ्यः अश्वान्तरेभ्यः अश्वविशेष रूपं भिन्नति व्यावर्तयति। विजातीयात् व्यावर्तकः धर्मः जातिः, सजातीयेभ्यः व्यावर्तकः सजातीयेभ्यः पदार्थेभ्यः व्यावर्तकः धर्मः भेदकः, भेदकः विशेषणम्। तो श्लिष्टैः भेदकैः नानार्थकैः विशेषणैः परस्य उक्तिः अप्रस्तुतस्य कथनम् यस्मिन् अलंकारे भवति स समासोक्तिः उच्यते। अत्र विशेषणवाचकानि पदानि यानि भवन्ति तानि अनेकार्थकानि भवन्ति, किन्तु तेषाम् अभिधा प्रकरणवशेन प्रस्तुते अर्थे नियमिता भवति। अप्रस्तुतः अर्थः अत्र व्यंजनया प्रतीयते, एवं प्रस्तुतः वाच्यः अप्रस्तुतः अर्थः व्यंग्यः भवति, व्यंजनाबोध्यः भवति। किन्तु श्लेषे द्वयोः अर्थयोः अभिधा विषयत्वम् अथवा अर्थश्लेषे लक्षणा विषयत्वं भवति। अतएव उदयमयते दिङ्मालिन्यम् इत्यादौ उक्तम्। अत्र यभिधायाः विभाकर शब्दे विद्यमानायाः यभिधायाः अनियन्त्रणात् द्वौ अपि अर्कभूपौ वाच्यौ स्तः। अर्कः भूपश्च वाच्यौ एवं विभाकर शब्दे वृत्ति ग्रंथे न प्रतीयते यत् मम्मटः शक्तिम् एव स्वीकरोति लक्षणां न, एकस्मिन् अर्थे लक्षणां न। किन्तु अन्ये जे पदार्थाः शब्दाः सन्ति उदयादयः तत्र लाक्षणिकत्वं स्वीक्रियते। एतत् सम्यगेव द्वितीय उल्लासे उक्तं वर्तते। संकेतितः चतुर्भेदः तत्र संज्ञारूपः अपि अर्थः संकेतितः, अतः अत्र भूपरूपः अपि अर्थः वाच्यः वर्तते। तत्र अर्थद्वये निरूपिता शक्तिः विभाकर शब्दे अस्ति। अत्र अभिधायाः प्रकरणवशेन नियमनं नास्ति, यतोहि अर्कभूपयोः उभयोः अपि प्राकरणिकत्वं वर्तते। किन्तु अत्र
समासोक्तौ श्लिष्टैः विशेषणैः परः अपि अर्थः प्रतीयते अप्रस्तुतः अपि अर्थः प्रतीयते किंतु श्लिष्ट विशेषणानां नानार्थकानां विशेषणानां अभिधा प्रकरणवशात् नियमिता भवति अन्यः अर्थः व्यंजनया प्रतीयते तब परोक्तिः भेदकैः श्लिष्टैः समासोक्तिः इति उक्तम्। उच्यते प्रकृतार्थ प्रतिपादक वाक्येन यत वाक्यम वस्तुतः प्रकृतम एव प्राकरणिकम एव अर्थम प्रतिपादयति तेन वाक्येन श्लिष्ट विशेषण माहात्म्यात् श्लिष्टानां विशेषणानां सामर्थ्यात् न तु विशेष्यस्यापि सामर्थ्यात् अत्र विशेष्यवाचकं पदम् एकार्थकम् एव भवति यत् अप्रकृतस्य अर्थस्य अभिधानम् अप्रकृतस्य अर्थस्य अभिधानं नाम न अभिधया बोधनम् अपितु अप्रकृतस्य अर्थस्य प्रतिपादनम् अभिधान शब्दस्य अत्र अर्थः प्रतिपादनं व्यंजन प्रतिपादनम् अभिधयापि भवति व्यंजनयापि भवति अत्र अप्रकृतस्य अर्थस्य अभिधानं प्रतिपादकत्वं यद् भवति वाक्ये तत् व्यंजनया भवति तो अप्रकृतस्य अर्थस्य व्यंजनया बोधनं सा समासेन संक्षेपेन अर्थद्वय कथनात् संक्षेपेन अर्थयोः द्वयस्य कथनात् एकेनैव वाक्येन द्वयोः अर्थयोः कथनात् बोधनात् तत्र एकः अर्थः वाच्यः अपरश्च व्यङ्ग्यः तो वाच्य व्यङ्ग्यार्थ द्वयस्य बोधनात् समासोक्तिः समासेन उक्तिः समासोक्तिः इति समासोक्ति शब्दस्य निर्वचनम् उक्तम ग्रंथकृता। अत्र समासोक्त्यलंकार विषये बहुधा अन्यत्र विचारितम् किंतु अत्र समासोक्तिः वर्तते तो समासेनैव निरूपणं वर्तते। एकम् उदाहरणं दत्तं प्राकृत गाथा वर्तते लहिवन तुझ बाहु फंसम जिये सकोवु उल्लासो इत्यादि प्राकृत गाथा वर्तते। संस्कृत छाया वर्तते लब्ध्वा तव बाहुस्पर्शम यस्याह कोपि भवत्युल्लासः जयलक्ष्मीस्तव बिरहे न खलु उज्ज्वला दुर्बला ननु सा। अत्र प्रसंगः अस्ति युद्धे विजयं प्राप्तवान् कश्चन राजा वीरगतिं प्राप्नोति। तदनन्तरं तस्य ये परिचारकाः सन्ति सेवकाः सन्ति अथवा अन्येपि ये सन्ति ते विलपन्ति स्वस्वामिनं स्मृत्वा विलपन्ति। ते स्वामिनम् उद्दिश्य वदन्ति यत् हे राजन् जयलक्ष्मीः
विजयश्री या वर्तते, विजयश्री भवता अधिगता, किंतु विजयश्री तव विरहे खलु निश्चयेन उज्ज्वला नास्ति, अपितु सा विजयश्री दुर्बला जाता वर्तते। उल्लसिता न भवति विजयश्री, विजयश्री शोभमाना नास्ति, सा जयश्री दुर्बला भवति। का जयश्री तर्हि उच्यते यस्याः कोपि उल्लासः भवति स्म, या जयश्री उल्लसिता निरन्तरं विकसिता उन्नत्यभिमुखी भवति स्म, कदा तो तव बाहुस्पर्शं लब्ध्वा, तव बाहवोः भुजयोः स्पर्शं लब्ध्वा, अर्थात तव भुज संगता, या जयश्री पूर्वम उल्लसति स्म, सा जयश्री जयलक्ष्मी तव विरहे उज्ज्वला नास्ति, अपितु दुर्बला वर्तते। अत्र जयलक्ष्मी शब्दः एकार्थकः। प्रसंगः वर्तते समरनिपतितं स्वामिनं प्रति एतत् उच्यते सेवकेन, अतः जयलक्ष्मी अत्र विजयश्री। तो जयलक्ष्मी इति विशेष्यवाचकं पदम् एकमेव अर्थम् अभिधया बोधयति, किंतु विशेषण रूपेण उक्तम् सा उज्ज्वला नास्ति। उज्ज्वल शब्दस्य अत्र अपरः अर्थः श्रृंगारः। श्रृंगारः शुचिरुज्ज्वलः। तो उज्ज्वलः अस्ति अस्याः इति उज्ज्वला, श्रृंगारवती सधवा नायिका इत्यर्थः प्रतीयते। अपरः अर्थः अत्र उज्ज्वला शब्दस्य अनुरागवती सश्रृंगारा काचन नायिका प्रतीयते। उज्ज्वला शब्दस्य श्लिष्टत्वात् अनेकार्थत्वात् जयलक्ष्मी पक्षे तो न उत्कर्षेण ज्वला न शोभमाना वर्तते, किंतु नायिका पक्षे श्रृंगारवती नास्ति, दुर्बला वर्तते। बाहु संबंधे विजयलक्ष्मी अपि समुल्लसति स्म, नायिका अपि कस्यचन नायकस्य बाहौ विराजमाना बाहु संबंधवती उल्लसति हर्षान्विता भवति। एवं लब्धा तव बाहुस्पर्शं यस्याः स कोपि उल्लासः भवति इति उपरि बाहुस्पर्श लाभादिकं यत् विशेषणं वर्तते तत् कस्यांचन नायिकायामपि संभवति।
एवं उज्ज्वला शब्दः श्रृंगारवतीं नायिकामपि प्रतिपादयति। किंतु जयलक्ष्मी इति पदं यत् वर्तते तत् एकस्यैव अर्थस्य विजयश्रियः बोधकम् अस्ति। एवं अत्र जयलक्ष्म्यां कस्याश्चन विधवायाः नायिकायाः व्यवहारस्य प्रतीतिः भवति। यथा काचन पूर्वा सश्रृंगारा सानुरागा सधवा तव नायकस्य कस्यचन बाहुस्पर्शं लब्ध्वा समुल्लसति, नायके नष्टे दुर्बला भवति, तथैव एषा जयलक्ष्मी वर्तते। एवं अत्र किंचित नायक बाहुस्पर्श जन्य समुल्लासवत्याः सश्रृंगारायाः सानुरागायाः नायिकायाः व्यवहारः प्रतीयते। असौ व्यवहारः अत्र जयलक्ष्म्याम् आरोपितः वर्तते। एतादृश व्यवहारवती जयलक्ष्मी जाता। वैधव्य वत् स्त्री व्यवहारवती एषा वर्तते जयलक्ष्मी। एवं अत्र श्लिष्ट विशेषण माहात्म्यात् यह जयलक्ष्म्यां परस्य अर्थस्य विधवायाः नायिकायाः प्रतीतिः भवति व्यवहारस्य आरोपः। तत्र बाहुस्पर्शादयः यानि विशेषणानि सन्ति तत्र अर्थगतः श्लेषः वर्तते। यतो हि तत्र बाहुशब्दस्थाने भुज संस्पर्शम भुज संयोगम इति कर्णेपि अर्थान्तरं भवति। लब्ध्वा प्राप्य उल्लासः इत्यनेन हर्षादिकं यदि प्रयुज्यते तदापि भवति। किन्तु उज्ज्वला शब्दे शब्दश्लेषः वर्तते। उज्ज्वला शब्दस्य स्थाने सश्रृंगारा शोभमाना प्रदीपिता इत्यादयः शब्दाः यदि प्रयुज्यन्ते तर्हि अर्थान्तरस्य प्रतीतिः न भवति। परोक्तिः भेदकैः श्लिष्टैः यत्र श्लिष्ट भेदक इति उपलक्षणं वर्तते। क्वचित् समान कार्यवशात् एवं च समान लिंगवशादपि समान लिंगवशादपि प्रस्तुते अप्रस्तुत व्यवहारस्य व्यंजनया प्रतीति भवति। अतएव साहित्य दर्पणे परिष्कृत्य उक्तं वर्तते यत् व्यवहार समारोपः प्रकृतेन्यस्य वस्तुनः तत्र उक्तं वर्तते कार्यलिंग विशेषणैः। कार्येण लिंगेन विशेषणेन च। जयलक्ष्मी इत्यत्र स्त्रीत्वं वर्तते।
नायिकायामपि स्त्रीत्वं वर्तते, अतः लिंग साम्यमपि अत्र हेतुः वर्तते। अतः विशेषणानां श्लिष्टत्वस्य उक्तिः इह उपलक्षणं भवति। एवं यह प्रस्तुतः अर्थः वाच्यः, अप्रस्तुतः अर्थः व्यङ्ग्यः भवति। व्यङ्ग्यार्थ व्यवहारः यत्र प्रस्तुते आरोप्यते एतदेवं प्रतिपादितम् अस्ति। अत्र जयलक्ष्मी शब्दस्य कान्तावाचकत्वं नास्ति। जयलक्ष्मी शब्दः अभिधयावृत्त्या यत्र कान्तां काञ्चन प्रियां नायिकां न प्रतिपादयति। अस्तु, अद्य एतावदेव। पुनः अग्रिमे दिने विचारः भविष्यति।